हरिः ओम श्री गुरुभ्यो नमः. These slokas are recorded by separating the stanza word by word for easy learning. Please share your feedback in the comment. Kindly subscribe and share to others. Om Namo Bhagavate Vasudevaya. Om Namo Narayanaya. श्रीमन्नारायणीयं दशकं 37 श्लोका 10. प्राप्ते सप्तमगर्भतां प्राप्ते सप्तमगर्भताम् अहिपतौ त्वत्प्रेरणात् अहिपतौ त्वत्प्रेरणात् प्राप्ते सप्तमगर्भतामहिपतौ त्वत्प्रेरणात् मायया मायया प्राप्ते सप्तमगर्भतामहिपतौ त्वत्प्रेरणान्मायया प्राप्ते सप्तमगर्भतामहिपतौ त्वत्प्रेरणान्मायया नीते माधवरोहिणीं नीते माधवरोहिणीं त्वम् अपि भोः त्वम् अपि भोः त्वमपि भोः त्वमपि भोः सत् चित् सुख एक आत्मकः सत् चित् सुख एक आत्मकः सच्चित् सुखैकात्मकः सच्चित् सुखैकात्मकः नीते माधवरोहिणीं त्वमपि भोः सच्चित् सुखैकात्मकः नीते माधवरोहिणीं त्वमपि भोः सच्चित् सुखैकात्मकः प्राप्ते सप्तमगर्भतामहिपतौ त्वत्प्रेरणान्मायया नीते माधवरोहिणीं त्वमपि भोः सच्चित् सुखैकात्मकः प्राप्ते सप्तमगर्भतामहिपतौ त्वत्प्रेरणान्मायया नीते माधवरोहिणीं त्वमपि भोः सच्चित् सुखैकात्मकः देवक्या जठरं विवेशिथ देवक्या जठरं विवेशिथ विभो संस्तूयमानः सुरैः विभो संस्तूयमानः सुरैः देवक्या जठरं विवेशिथ विभो संस्तूयमानः सुरैः देवक्या जठरं विवेशिथ विभो संस्तूयमानः सुरैः स त्वं कृष्ण स त्वं कृष्ण विधूय रोगपटलीं भक्तिं परां देहि मे भक्तिं परां देहि मे स त्वं कृष्ण विधूय रोगपटलीं भक्तिं परां देहि मे स त्वं कृष्ण विधूय रोगपटलीं भक्तिं परां देहि मे देवक्या जठरं विवेशिथ विभो संस्तूयमानः सुरैः स त्वं कृष्ण विधूय रोगपटलीं भक्तिं परां देहि मे देवक्या जठरं विवेशिथ विभो संस्तूयमानः सुरैः स त्वं कृष्ण विधूय रोगपटलीं भक्तिं परां देहि मे प्राप्ते सप्तमगर्भतामहिपतौ त्वत्प्रेरणान्मायया नीते माधवरोहिणीं त्वमपि भोः सच्चित् सुखैकात्मकः देवक्या जठरं विवेशिथ विभो संस्तूयमानः सुरैः स त्वं कृष्ण विधूय रोगपटलीं भक्तिं परां देहि मे प्राप्ते सप्तमगर्भतामहिपतौ त्वत्प्रेरणान्मायया नीते माधवरोहिणीं त्वमपि भोः सच्चित् सुखैकात्मकः देवक्या जठरं विवेशिथ विभो संस्तूयमानः सुरैः स त्वं कृष्ण विधूय रोगपटलीं भक्तिं परां देहि मे प्राप्ते सप्त
सप्तमगर्भतामहिपतौ त्वत्प्रेरणान्मायया नीते माधवरोहिणीं त्वमपि भोः सच्चेत्सुखैकात्मकः देवक्या जठरं विवेशिथ विभो संस्तूयमानः सुरैः सत्वं कृष्णविधूय रोगपटलीं भक्तिं परां देहि मे प्राप्ते सप्तमगर्भतामहिपतौ त्वत्प्रेरणान्मायया नीते माधवरोहिणीं त्वमपि भोः सच्चेत्सुखैकात्मकः देवक्या जठरं विवेशिथ विभो संस्तूयमानः सुरैः सत्वं कृष्णविधूय रोगपटलीं भक्तिं परां देहि मे।